वेदव्यासो भगवान् ऋषिः अनुष्ठच्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो नामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्ठच्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो अध्यक्षम् सुवन्नित्यम् सर्वदुःखादिको भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् स्मरेदच्चेन्नरः सदा परमम् परमय्यो महद्ब्रह्म परमय्यः परायणम् पवित्राणाम् पवित्रय्यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूतानाम् योग्यः यः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयन्ति पुनरेव न्वेषी अन्यमस्मदिच्छसाधयित्या नमो देवि निर्वृतेभ्यमस्तु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च स्वतराय च ॐ नमो भगवते रुद्राय ॐ भक्ताय निर्वृतये नमः ॐ भूर्भुवस्सुवः ॐ गम् नमः शम्भवे च मयो भवे च नमः शिवाय च मायामि ब्रह्मणा वन्दमानस्तदाशास्त्रैयमानो भवद्भिः अहेतमानो वर्णय रुद्रोहम् त्वकु हस्ते गतैः सर्व पापैः प्रमुच्यते सर्व भूतेषु अपराधितो भवति ततो भूत प्रेत पिशाच बद्ध ब्रह्मराक्षस यक्ष यमदूत शाकिनी ढाकिनी सर्पिषु आपद तस्कर अग्नि ज्वरादि उपद्रवादि उपघाताः सर्वे ज्वलन्तम् पश्यन्तु मां रक्षन्तु मम कुटुम्बं रक्षन्तु मम यजमानकं रक्षन्तु मम ग्रामे सर्वे जनानां रक्षन्तु गजम् व्यालयज्ञसूत्रमिन्दुशेखरम् कृपाकरम् नारदादियोगिवृन्दवन्दितम् दिगम्बरम् काशिकापुराधिनाथकालभैरवम् भजे काशिकापुराधिनाथकालभैरवम् भजे काशिकापुराधिनाथकालभैरवम् भजे भानुकोटिभास्वरम् भवाब्धितारकम्बरम् नीलकण्ठमीप्सितार्थदायकम् त्रिलोचनम् कालकालमम्बुजाक्षमक्षशूलमक्षरम् काशिकापुराधिनाथकालभैरवम् भजे कापुराधिनाथकालभैरवम् भजे ज्योतिगुष्यश्चयः रुद्रो असुरो महादेवः शब्दो मारुतम् वृक्षयेन्द्रासङ्गयः देवेषु श्रयध्वम् तृतीयेषु श्रयध्वम् तृतीयाश्चतुर्थेषु श्रयध्वम् पञ्चमेषु श्रयध्वम् पञ्चमाष्टमेषु श्रयध्वम् प्रस्थानश्चमे शुक्रश्चमे भञ्जीशमाग्रहणश्चमे वैश्वरेवश्चमे ध्रुवश्चमे वैश्वान
ग्रहाश्रमेति ग्राह्याश्रमे वैश्वरेवश्रमे वरत्पदीयाश्रमे वाहेन्द्रश्रमे आदित्यश्रमे सारित्रश्रमे सारस्वतश्रमे औष्णश्रमे वात्ये भरश्रमे हादियोश्रमे इन्द्रश्रमे बर्हिश्रमे वेदिश्रमे विष्णुयाश्रमे दुःखश्रमे समसाश्रमे ग्रामानश्रमे स्वरमश्रम उपरमाश्रमे दिशवने शमे द्रोणकदशश्रमे वागव्याश्रमे पूतभुज्जमहाधवनीयश्रमाग्ने श्रीवेदव्यास भगवान् ऋषिः अनुष्कृच्छन्तः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो अध्यक्षम् सुवन्नित्यम् सर्वदुःखादिको भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् स्मरेदच्छेन्नरः सदा परमय्यो महद्ब्रह्म परमय्यः परायणम् पवित्राणाम् पवित्रज्ञो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूतानाम् योग्यः यः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् प्रलयम् यान्ति पुनरेव युगम् न्वेषी अन्यमस्मदिच्छसादयित्या नमो देवि निर्वृतेभ्यमस्तु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च स्वतराय च ॐ नमो भगवते रुद्राय ॐ भक्ताय निर्वृतये नमः ॐ भूर्भुवस्सुवः ॐ गं नमः शम्भवे च मयो भवे च नमः शिवाय च मायामि ब्रह्मणा वन्दमानस्तदाशास्त्रैयमानो भवद्भिः अहेतमानो वर्णयः रुद्रोहम् त्वकु हस्ते गतैः सर्व पापैः प्रमुच्यते सर्व भूतेषु अपराधितो भवति ततो भूत प्रेत पिशाच बद्ध ब्रह्मराक्षस यक्ष यमदूत शाकिनी ढाकिनी सर्पिषु आपद तस्कर अग्नि ज्वरादि उपद्रवादि उपघाताः सर्वे ज्वलन्तम् पश्यन्तु मां रक्षन्तु मम कुटुम्बं रक्षन्तु मम यजमानकं रक्षन्तु मम ग्रामे सर्वे जनानां रक्षन्तु మాది అయ్యప్ప సాంగ్ గ్రూప్ లో పెడదాం.
देवराजसेव्यमानपावनाघ्रिपङ्कजम् व्यालयज्ञसूत्रविन्दुशेखरम् कृपाकरम् नारदारियोगिवृन्दवन्दितम् दिगम्बरम् काशिकापुराधिनाथकालभैरवम् भजे अधिनाथकालभैरवम् भजे काशिकापुराधिनाथकालभैरवम् भजे भानुकोटिभास्वरम् भवाब्धिदारकम्बरम् नीलकण्ठवीक्षितार्थदायकम् त्रिलोचनम् कालकालमम्बुजाक्षमक्षशूलमक्षरम् काशिकापुरा ओम प्रमथाधिपाय नमः ओम मृत्युंजयाय नमः ओम सूक्ष्मधनवे नमः ओम जगद्व्यापिने नमः ओम जगद्गुरवे नमः ओम गौरीशाय नमः महाभ्याजनकाय नमः ओम चारिविक्रमाय नमः ओम रुद्राय नमः ओम भूतवे नमः ओम स्थानवे नमः मेरुबुद्ध्याय नमः ओम दिगम्बराय नमः ओम अष्टमूर्तये नमः ओम अनेकात्मने नमः ओम सात्विकाय नमः विग्रहाय नमः ओम शाश्वताय नमः ओम अनन्तपरशवे नमः ओम अजाय नमः सर्वोच्चकाय नमः ओम प्रणाय नमः ओम पुष्पतये नमः ओम देवाय नमः ओम महादेवाय नमः विद्याय नमः ओम हरये नमः ओम पूर्णतभिदे नमः ओम अव्यग्राय नमः वृषाधाराय नमः जल्दी निकल लूँ पार्ट दिख रहा है। ओम ज्येष्ठाय नमः ओम श्रेष्ठाय नमः ओम रुद्रे नमः ओम काले नमः ओम कल्लकन्ये नमः ओम मलकन्ये नमः ओम मलप्रभन्ये नमः ओम सर्वबलमन्ये नमः ओम मनोन्मन्ये नमः नानाविध परमवक्त्रपुत्रो यो ब्रह्मा ब्रह्मणवृद्धभाग प्राणेश्वर पुत्रभासा ईशानो देवदनाय तदानस्तयो
देवेषु श्रेष्ठम् प्रथमाद्वितीयेषु श्रेष्ठम् द्वितीयास्तुतीयेषु श्रेष्ठम् तृतीयास्तुतीयेषु श्रेष्ठम् चतुर्थाः पञ्चमेषु श्रेष्ठम् पंचमाः षष्ठेषु श्रेष्ठम् सप्तमेषु श्रेष्ठम् सप्तमाः अष्टमेषु श्रेष्ठम् अष्टमाः नवमेषु श्रेष्ठम् नवमाः दशमेषु श्रेष्ठम् दशमाः एकादशेषु श्रेष्ठम् एकादशाः द्वादशेषु श्रेष्ठम् द्वादशाः त्रयोदशेषु श्रेष्ठम् त्रयोदशाः चतुर्दशेषु श्रेष्ठम् चतुर्दशाः पञ्चदशेषु श्रेष्ठम् पहाड़ देखो, पहाड़ देखा जाऊनी, बादल से पूरा घोड़े होगी, पहाड़ देखा जाऊनी। मंदिर फांका है, मंदिर है आश्रम है गाधे। हाँ आज दिन टाइम रही गाधुआ पाधुआ सरला काली सकाल काली बात काली दिन 8-9 ఆత్మీయ గోదావరి ఛానల్ను సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.